वीरः हनुमान् सीतादर्शनम्। या नगरी केनापि प्रवेष्टुम् अशक्या इति ख्याता आसीत् तां नगरीं प्रविष्टवान् अस्ति हनुमान्। लङ्कानगरस्थान् विविधान् प्रासादान् वैविध्येन शोभतः राक्षसान् वैविध्यपूर्णान् तेषां व्यवहारान् च कुतूहलेन पश्यन् अग्रे गच्छन् अस्ति सः। राक्षसाः यज्ञदीक्षादीक्षिताः कुत्रचित् दृश्यन्ते चेत् अन्यत्र कुत्रचित् अपक्वं मांसं खादन्तः दृश्यन्ते। श्मश्रुजटादिभिः आवृताः सर्वाणि अङ्गानि कम्पयन्तः विचित्रं व्यवहरन्तः कुत्रचित् दृश्यन्ते। अन्यत्र कुत्रचित् शत्रुनाशनार्थम् अभिचारहोमे निरताः दृश्यन्ते। विविधानाम् आयुधानां प्रयोगम् अभ्यस्यन्तः अपरत्र दृश्यन्ते। वामनाः विकृताकाराः कृष्णवर्णीयाः तु तत्र तत्र दृश्यन्ते। कुत्रचित् सुन्दराङ्गाः अपि दृश्यन्ते। विचित्रम् एतत् नगरम्। एतस्य सौन्दर्यं मनः आकर्षति चेत् अत्र निवसतां राक्षसानां व्यवहारः भीतिं जुगुप्सां च जनयति इति आलोचितवान् हनुमान्। मार्गे मार्गे सञ्चरन् सः एकं यामं यापितवान्। तावता आकाशे चन्द्रः दृष्टः। सर्वत्र चन्द्रिका प्रसृता। चन्द्रिकायां विराजमानं विशेषालङ्कारेण बहुभिः अट्टेः च शोभमानं भवनं दृष्ट्वा एव हनुमान् चिन्तितवान् यत् एतत् रावणस्य भवनम् इति। कुतूहलेन अन्तः गतवान् हनुमान्। रावणनाम्ना क्रियमाणः जयघोषः दूरात् एव सुस्पष्टं श्रूयते स्म। तेनैव सह स्त्रीणां मधुरः कण्ठस्वरः अपि श्रूयते स्म। भवनस्य अलङ्कारे आत्मनः अलङ्कारे च मग्नाः रावणानुचाराः तत्र तत्र दृश्यन्ते स्म। तत्र बह्व्यः सुन्दर्यः दृश्यन्ते स्म। एतासु मया अन्विष्यमाणा सीता कुत्रापि स्यात् वा इति जागरूकतया दृष्टवान् हनुमान्। किन्तु तेन सीता कुत्रापि न दृष्टा। ताः स्त्रियः सौन्दर्येण असदृश्यः आसन्, तथापि सीतासमानता तु कस्याः अपि न आसीत्। रामरूपी हनुमान् तत्र स्थलानुगुणं रूपं परिवर्तयन् अग्रे गच्छन् अस्ति। रावणगृहे एव कुत्रापि स्यात् सीता इति भावयति हनुमान्। अतः सः रावणगृहं सुसूक्ष्मं परिशीलयन् अस्ति। रावणगृहस्य भित्तिः रजतमयी, तोरणानि च सुवर्णमयानि, मणिमाणिक्यादिभिः युक्तानि च। तस्मान् भवने उत्तमाः अश्वाः गजाश्च पालिताः दृश्यन्ते। दिनरात्रिभेदं विना पुरुषाः स्त्रियः च सञ्चरन्तः भवन्ति तत्र। अतः रात्रिः अपि तत्र दिनायते। सर्वत्र भोगसाधनानि दृश्यन्ते। घोराकाराः क्रूराः कृष्णवर्णीयाः राक्षसाः राक्षसकार्ये नितराः सन्ति। तस्मिन् भवने सुन्दरतया अलङ्कृताः बहवः प्रकोष्ठाः आसन्। सर्वेषु प्रकोष्ठेषु मृदुलाः तल्पाः, मृदुलाः आसन्दाश्च आसन्। यदा भोगसाधनेच्छा अधिका भवति तदा लङ्कानगरस्य ज्येष्ठाः अधिकारिणः अत्र आगत्य मनः विनोदयन्ति। एतत् सर्वं पश्यन् उपरितनम् अट्टं गतवान् हनुमान्। तत्र पुष्पकविमानं दृष्टं तेन। तस्मिन् विमाने पर्वताः, नद्यः, वृक्षाः, लताः, गुल्माः च तथा चित्रितानि आसन् यत् तानि दर्शनमात्रेण वास्तविकानि इत्येव भान्ति स्म। एतत् पुष्पकविमानं पूर्वं कुबेरस्य आसीत्। रावणेन कुबेरात् बलात् वशीकृतम् आसीत् तत्। एतस्मिन् विमाने बहवः जनाः सुखेन उपवेष्टुम् अर्हन्ति स्म। विमानम् आन्तं दृष्ट्वा अधः आगतवान् हनुमान्। रावणभवने इतोपि बहुषु भागेषु अन्वेषणं करणीयम् अस्ति तेन।
अन्वेषणं कुर्वन् हनुमान् रावणस्य अन्तःपुरं प्रविष्टवान्। अन्तःपुरे समग्रे दीपाः ज्वलन्ति स्म। रावणस्य पत्नीभिः आवृतम् अस्ति अन्तःपुरम्। तासु काश्चन रावणेन बलात् आनीय अन्तःपुरे योजिताः राजकन्याः, अन्याः काश्चन रावणस्य पराक्रमं श्रुत्वा दृष्ट्वा वा तस्य अन्तःपुरम् आगताः। अन्तःपुरे बहव्यः निद्रामग्नाः आसन्। नृत्ये, गाने, वाद्यवादने, चामरवीजने, पादनोदने एतादृशेषु अन्येषु कार्येषु मग्नाः ताः तत्र तत्रैव निद्रां प्राप्तवत्यः आसन्। काश्चन वाद्यानि उपधानीकृत्य स्वापन्ति चेत् अन्याः आलम्ब्य स्वपन्ति। एकैकम् अपि तीक्ष्णया दृष्ट्वा पश्यन् एषा सीता न इति निश्चिन्वन् अग्रे गच्छति हनुमान्। एवं परिशीलयन् सः मणिमये मञ्चे सुप्तवन्तं रावणम् अपि दृष्टवान्। दूरात् दृष्टं चेत् क्रीडार्थं निर्मितः लघुपर्वतः इव दृश्यते स्म सः। तस्य हस्ताः फणां प्रसार्य स्थिताः सर्पाः इव दृश्यन्ते। श्रीगन्धचन्दनादिभिः लिप्तम् आसीत् तदीयं शरीरम्। विविधैः आभरणैः विभूषितम् आसीत् अपि तत्। तस्य पार्श्वे अन्यस्मिन् मणिमये मञ्चे सर्वाभरणभूषिता मन्दोदरी शयिता आसीत्। तस्याः मुखं सम्यक् परिशीलितवान् हनुमान्। एषा एव सीता इति भ्रान्त्या क्षणकालं चिन्तितवान् सः। तस्य मनः विकसितम् अभवत्। अनन्तरक्षणे एव स च आनन्दः समूलं नष्टः। धिक् मम विवेकम्, रामविरहतप्ता सीता आभरणानि कथं धरेत्? एवं गाढनिद्रायां कथं मग्ना भवेत्? परपुरुषस्य पार्श्वे एव सुखेन कथं वा निद्रां कुर्यात्? भ्रान्तिः मम। महापुरुषः रामः यां स्मरन् अहोरात्रम् अश्रूणि स्रावयति सा एतादृशी न स्यात् एव। सा म्लानवदना रामनामस्मरणतत्परा च स्यात्। रावणस्य पार्श्वे सुखेन सुप्तवतीं सीतां भावितवान् खलु अहम्। अहो अविवेकः मम इति खेदम् अनुभूतवान् सः। ततः प्रस्थाय हनुमान् पुष्पोद्याने चित्रशालायां च सीताम् अन्विष्टवान्, किन्तु कुत्रापि न दृश्यते सीता। रामेण तदा तदा यथा सन्दिह्यते तथा सीता प्राणैः वियुक्ता स्यात् वा, अथवा एषा वशं न आगता इति कोपेन रावणः एव तां संहृतवान् स्यात् वा, अथवा एताः घोराः राक्षसः तां खादितवत्यः स्युः वा। एतासां दर्शनेन विदीर्णहृदया सीता प्राणान् त्यक्तवती स्यात् वा। यद्येवं न स्यात् तर्हि एतावता सा मम दृष्टिपथम् आगच्छेत् एव खलु, यतः लङ्कायां प्रतिकोणम् अन्विष्टं मया। यदि जीवति तर्हि तया स्थितं स्थलं कुत्र स्यात्? एषा लङ्का मायाविनां वासस्थानम्, अतः रहस्यस्थानानि इतोऽपि कानिचन भवितुम् अर्हन्ति। अन्वेषणार्थम् आगतेन मया धैर्येण इतोऽपि अन्वेष्टव्यम्। वृथा चिन्तया कालः न यापनीयः इति चिन्तयन् आत्मनि धैर्यं पूरयित्वा पुनरपि अन्वेषणे उद्युक्तः जातः हनुमान्। पातालगृहाणि, कूपाः, कासाराः च अन्विष्टाः तेन। सर्वत्र राक्षसः दृश्यन्ते, न तु सीता। सुन्दरी काचित् दृष्टा चेत् हनुमतः आशा प्रवर्धते, किन्तु सा सीता न इति ज्ञातवतः तु तस्य मनः मुकुलितं भवति। सः पुनः अग्रे गच्छति। रावणेन आकाशमार्गेण सीता यदा आनीयमाना आसीत् तदा एव पतिता सीता प्राणान् त्यक्तवती स्यात् वा, अथवा रामम् एव स्मरन्ती उपवासम् आचरन्ती मृता स्यात् वा। सर्वत्र अन्वेषणस्य अनन्तरम् अपि सीता न दृष्टा चेत् मया समुद्रस्य प्रतिलङ्घनं न क्रियते। समुद्रतीरे एव चितां प्रज्वाल्य
प्राणान् अर्पयिष्यामि इति चिन्तयन् अग्रे गच्छति हनुमान्। तावता अन्यः विचारः मनसि आगतः। एतस्य सर्वस्य कारणं रावणः। अतः स एव मारितः चेत् सर्वेषां तृप्तः स्यात्। अथवा रावणं यज्ञपशुम् इव बद्ध्वा आकृष्य नीत्वा लक्ष्मणसहितस्य रामस्य पादयोः पुरतः पातयिष्यामि इति। एवं बहुधा चिन्तयन् गच्छन् हनुमान् दूरे उन्नतैः वृक्षैः युक्तं किञ्चन वनं दृष्टवान्। अत्रापि मया अन्वेषणं करणीयम् इति निश्चित्य हनुमान् अग्रे गतवान्। यदा वनस्य समीपं गतं तदा मन्दानिलस्पर्शेन तस्य हृदयं विकसितम् अभवत्। वनस्य शान्तं सौन्दर्यम् अव्यक्तम् आनन्दं जनयति स्म। एतेन नूतनम् उत्साहं प्राप्य हनुमान् उत्प्लवनं कुर्वन् वनस्य प्राकारस्य उपरि उपविष्टवान्। वने तालवृक्षाः, आम्रवृक्षाः, अशोकवृक्षाः, चम्पवृक्षाः, सालवृक्षाः, बकुलवृक्षाः च आसन्। सर्वे ते उन्नताः। स च वसन्तकालः इत्यतः ते वृक्षाः पुष्पविताः आसन्। हनुमान् शरीरं लघूकृत्य तं वनसमूहं प्रविष्टवान्। वृक्षात् वृक्षं गच्छन् सः अग्रे गतवान्। अपरिचितस्य आगमनात् भीताः पक्षिणः कलरवं कृतवन्तः। शाखाभ्यः पतितैः पुष्पैः आवृतः हनुमान् पुष्पमयः जातः। ततः अल्पे दूरे रमणीयः कासारः दृष्टः। कासारतीरे रमणीयानि आसनानि आसन्। मध्ये मध्ये रजतमयाः सुवर्णमयाः च कृत्रिमाः वृक्षाः अपि आसन्। अशोकवृक्षबहुले एतस्मिन् वने कश्चन क्रीडापर्वतः अपि आसीत्। क्रीडापर्वतस्य शिखरं सुवर्णेन निर्मितम् आसीत्। तस्मिन् पर्वते विविधवर्णीयाभिः शिलाभिः निर्मितानि गृहाणि अपि आसन्। गृहाणां मध्ये काचित् जलधारा मन्दं सशब्दं प्रवहति। हनुमान् अधिकैः पर्णैः युक्तस्य वृक्षस्य उपरि उपविश्य आत्मानं प्रयत्नेन गोपयन् परितः पश्यन् अस्ति। ततः अल्पे दूरे चैत्यप्रासादः कश्चन आसीत्। तस्य प्रासादस्य सहस्रं स्तम्भाः। हनुमान् कुतूहलेन अग्रे गतवान्। तस्मात् प्रासादात् अनतिदूरे वृक्षस्य अधः काचित् क्षीणकाया म्लानवदना सुन्दरी दृष्टा। इतः पूर्वं राक्षसीषु दृष्टं विकृतं लक्षणम् एकम् अपि नास्ति एतस्याम्। एषा निश्चयेन सीता एव। अहो सीता दृष्टा मया, धन्योऽहम् इति स्वगतं वदन् रामनाम जपितवान् हनुमान्। सीतायाः शरीरं सर्वथा क्षीणम् आसीत्। तया धृता शाटिका निरतां मलिना आसीत्। दुःखसूचकानि अश्रूणि निरन्तरं नेत्राभ्यां निस्सरन्ति। केशाः प्रसाधनरहिताः। तां परितः राक्षसस्य उपविष्टाः दृश्यन्ते। ऋष्यमूकपर्वते पातितानि आभरणानि यस्याः शाटिकायाः भागेन बध्नानि आसन् ताम् एव शाटिकां धृतवती दृश्यते एषा। तया तत्र पातितानि आभरणानि कानि इति रामेण उक्तम् अस्ति। तानि एव आभरणानि एतस्याः शरीरे न दृश्यन्ते। अतः एषा सीता एव इत्यत्र नास्ति सन्देहः इति निश्चितवान् हनुमान्। आनन्दातिरेकवशात् किं करणीयम् इति न ज्ञायते हनुमता। किन्तु राक्षस्यः काश्चन इतोपि जागरिताः सन्ति इत्यतः प्रयत्नेन आत्मा गोपनीयः अस्ति तेन। अतः सः आनन्दजनितम् उद्वेगं कथमपि निगृह्य स्थितः अस्ति। रात्रेः अन्तिमः यामः अपि अतीतः इव। दूरे कुत्रचित् राक्षसैः आरब्धं वेदपठनं श्रुतं हनुमता। ततः अल्पे एव काले मङ्गलवाद्यध्वनिः अपि श्रुतः। एतत् श्रुत्वा जागरितः अभवत् रावणः। जागरणशमनन्तरम् एव सीता स्मृता तेन। अतः
सः झटिति आत्मानम् अलङ्कृत्य सीतासमीपं प्रस्थितवान्। दूरात् एव रावणस्य आगमनं दृष्टवान् हनूमान्। शताधिकस्त्रियः रावणम् अनुसृत्य आगच्छन्त्यः आसन्। तासु काश्चन चामरेण विजयन्ती स्म, अन्याः काश्चन सुवर्णमयान् दीपान् गृहीतवत्यः आसन्। काश्चन सुवर्णपात्रेषु स्थितं जलं सिञ्चन्त्यः अग्रे गच्छन्ति। अन्याः काश्चन धीराः खड्गादीनि आयुधानि गृहीत्वा तम् अनुसरन्ति। काचित् रावणस्य उपरि छत्रं गृहीतवती अस्ति। यदा ताः भूमौ पादानि स्थापयन्ति तदा नूपुराणां मधुरः निनादः श्रूयते। दीपानां प्रकाशे हनुमान् रावणं सम्यक् अवलोकितवान्। रावणः इदानीं किं करिष्यति इति द्रष्टव्यम् इति हनूमतः कुतूहलम्। अतः सः मन्दम् अधस्तनशाखाम् आगत्य शाखाद्वयस्य मध्ये दृढम् उपविष्टवान्। मूर्तिमती शोकदेवता इव स्थितां सीताम् उद्दिश्य रावणः एवम् उक्तवान्। सीते, मां दृष्ट्वा भीता भवति किमर्थम् अङ्गानि सङ्कुचितानि कृत्वा उपविष्टवती? भवत्याः सौन्दर्येण क्रीतः अस्मि अहम्। मम समीपम् आगच्छतु कृपया। मत्तः अन्यतः वा अल्पम् अपि भयं नास्ति भवत्याः। एतावन्ति दिनानि गतानि चेदपि मयि प्रीतिः न उत्पन्ना वा? यावत् भवती प्रीत्या मत्समीपं न आगच्छति तावत् अहं भवतीं न स्पृशामि। दुःखं त्यजतु। मलिनानि वस्त्राणि अपनीय पट्टवस्त्राणि धरतु। उपवासव्रतं परित्यजतु। केशप्रसाधनं करोतु। पुष्पमालां धृत्वा आभरणैः आत्मानम् अलङ्करोतु। शक्तिदायकानि पानीयानि आमोदजनिकां सुरां च पिबतु। कोमले तल्पे शयनं करोतु। स्वेच्छया विहरन्ती सुखम् अनुभवतु। भवादृशी सुन्दरी लोके अन्या नास्ति एव। मयि अनुरागं प्रदर्शयतु। भवतीं पट्टमहिषीं करिष्यामि। अमूल्यम् एतत् यौवनं व्यर्थं मा करोतु। यौवने एव सुखानि अनुभोक्तव्यानि। अरण्यं गतः रामः एतावता क्रूरैः मृगैः खादितः स्यात्। अतः तं रामं हृदयमन्दिरात् निष्कास्य मम मूर्तिं तत्र प्रतिष्ठापयतु। रामः इतोपि जीवति इति भ्रमः भवत्याः। अथवा यदि सः जीवेत तर्हि अपि सामान्यः मानवः सः अत्र आगन्तुं नार्हति। अतः रामः अत्र आगच्छेत् इति भ्रमं परित्यजतु। सौभाग्यलक्ष्मीं पुरस्करोतु। मां च तोषयतु इति अनुवर्तते।